शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे ॐ नमो विष्णवे प्रभ विष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कङ्कमत्यन्तप्राप्नुयुर्माण वा शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किम् जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मो वाच जगत् प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः स ततोत्थितः समेव नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यञ्च यजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन् नित्यम् सर्वदुःखातिको भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूत भवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरी काक्षम् स्ववैरच्येन्नरः सदा परमम् यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमं यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् च भूतानाम् यो वेयक्तिला यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः तथा देवो भगवान् देवकी सुखः अमृतां शुद्भवो बीजम् शक्तिर्देवकी प्रसामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभविष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्भवो भानुरिति बीजम् देवकी नन्दन श्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव, देव परमो की की इति परमो मन्त्रः शङ्ख बृन्दकीचक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामर्थति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतु सुदर्शनकाल इति श्री विश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे जपे विनियोगः ज्ञानम् क्षीरो प्रदेशे विलसत् सैकते मौक्तिकाना माला क्लुप्ता सनस्थ स्फटिक मणि निभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्त पीयूष वर्षैः आनन्दीन पुनीयादरि नरिण गदा शङ्खपाणिर्मुकुन्दः भुः पादौ यस्य नाभिर्वीरसुरलीलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाशिरोद्यौ मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुरनरखग गोभोगि गन्धर्वदैत्यैः चित्रम् रं रम्यते तम् धृभुवन वपुषुम् विष्णुमीशम् नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजन शयनं पद्मनाभं सुरेश विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगि हृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामम् पीतकौशेयवासं श्रीवत्साङ्कम् कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकाय दाक्षम् विष्णुम् वन्दे सर्वलोकैकनाथम् नमः समस्त भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ सशङ्ख चक्रं सकिरीटकुण्डलं सपीत वस्त्रं सरसि रुभेक्षणम् सहारवक्षस्थलशोभि कौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत् साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमश विश्वम् विष्णुर्वयत्कारो भूतभव्यभवत्प्रभुः भूतहृद्भूतपृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमा अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेत प्रधानपुरुषेश्वरः नारसिंहव पुश्रीमान् केशवः पुरुषोत्तमः सर्व शिव स्थाणुर्भूता सम्भवो भावनो भक्ता प्रभव प्रभुरीश्वरः स्वयं भूष्यम्बुरादित्यपुष्कराक्षोमः निधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो विश्वकर्मा मनुस्पष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रित कुब्धाम पवित्रम् मङ्गलम् परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेशरणं शर्म विश्वरेत प्रजा भवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजत् सर्वादिरच्युतः वृषा कपिरवेयात्मा सर्वयोगविः श्रुतः वसुर्वसुमनाः सत्य समात्मा संविद समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा ब्रुर्विश्वयो निःश्युतिश्रवाः अमृतशाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदां यंगो वेदांगो वेदविद कवि ही लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कर्ता कर्ता चतुरात्मा चतुर व्यूह चतुर दंश चतुर भुजा है ब्राज्यस्तुर भोजनम् भक्ता सहिष्णुर्जगदादिजा है आनागो विजयोजेता विश्वयोनिपुनर्वसु अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्मः द्युतिः अनिर्देश्य वपुश्रीवा न आत्मा महाधृधृ महे मही भर्ता श्रीनिवासः सदङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुः पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धि स्थिरः अजो दुर्मर्षास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिष सग् वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीवान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षहस्रपाद आवर्तनो निवृत्तात्मा संवृतस्सम्प्रमर्दनः अधः संवर्तको भङ्गिरनिरोधरणी सुप्रसाद प्रसन्नात्मा विश्व सत्कर्ता सत्कृतः साधु जन्धुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुजिः सिद्धार्थः सिद्धसङ्कल्पसिद्धिदः सिद्धि साधनः वृषा हि वृषभो विष्णुर् वृषपर्व वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैक रूपो बृहद्रूपश्यिपि विष्टप्रकाशनः प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रां शुर्भास्कर अमृतां शुद्धवो भानुशश बिन्धुः सुरेश्वरः औषधं जगदत् सेतुः सत्यधर्मपराक्रमः भूतभव्य भवन्नाथ पवन पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत वासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्दो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तार शूरशौरिजनेश्वरः अनुकूलश्च तावत्त पद्मीपद्मनि भेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भ शरीरभृद् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविहरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दमोदरः सह महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोवणो देवः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परद्धित् परमस्पष्टस्तुष्ट पुष्ट शुभे क्षणः रामो विरामो विरतो मार्गो नेयो नेयोनयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणव पृतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुर्शन काल परमेष्ठी परिग्रहः उग्रत् संवत् दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुप्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्म यूपो नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञैद्यो महेद्यश्च क्रतुः सत्रं सदा गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस्सु मुखस्सूक्ष्मस् सुघोषस्सु फलस्सु हृदि मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वशोऽव्यापीनैकात्मा नैकर्म कृद् वत्सरो वत्सरो वत्सी रत्नोधनीश्वरः धर्मीक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः लभस्ति लेमिस्सप्तस्तत्सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देव उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कविन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः विनयो जयः सत्यसन्धो जीवो विनयिता साक्षी भून्दो मिद विक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोन्तकः अजो स्वाभाव्यो आनन्दो नन्दनो नन्दः सत्य धर्मा त्रिविक्रमः महर्षिकिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपुरस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत महावराहो गोविन्द सुषेणः कनकङ्कनी दुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः मेधास्वाङ्गो जि कृष्णो दृढ सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् बरहानन्दी वनमाली हरायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गति सप्तमः सुधन्वाखण्ड परशुदारुणो द्रविण प्रदः दिवस्पृक् सर्व दिव्यासो वाचस्पतिरयो निजः त्रिसामासामगस्साम निर्वाणम् भेषजम् भिषद् संन्यासकृच्छमशन्तो निष्ठा शान्तिपरायणम् शुभोङ्गन्तिदृष्टा कुमुदकुवलेशयः गोहितो गोपति दे गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप कृत् शिवः श्रीमत्सदक्षा श्रीवास श्रीपतिः श्रीमताम्बरः श्रीर श्री श्रीनिवास श्रीनिधि श्रीनिभावरः श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिछिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकराशनः अचुष्मारच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नोमित विक्रमः कालनेमिनि हावीर शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवक्केशिहा हरिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म दृद्ब्रह्म ब्रह्म ब्रह्म निवर्धनः ्रह्म विब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः प्रियः महाकमो महाकर्मा महातेजामोहो रगः महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थगरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसु वासु हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुः श्रेष्ठः सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासुनिलयो ललः दर्पः दर्पदो द्रुग्तो दुर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् ूर्तिरव्यक्त शतमूर्तिश्शता श्यता एको नैकस्य वक्र किं यत्तत्पदमनुत्तमम् भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गी वीरः विषवशून्यो घृता क्षीरचरश्चरः अमानी मान्यो लोक स्वामी सुमेधामेधजोधन्य सत्यमेधा धरा धरा है ते जोव्रजो जुदिदरस सर्वशत्रब्रदंबरा है प्रक्रहो निक्रहो व्यक्रो नैकशंगो गदा गदा है चतुर मूर्तिस चतुर चतुरात्मा चतुर, चतुर, चतुर भावस चतुर समावत्तो निवृत्तात्मा निवर्तात्मा दुर्जयोद्धर दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गतन्तुस्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाचन शृङ्गी जयन्तः सर्वविद्य सुवर्णबिन्दु सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुद कुन्द कुन्द पर्जन्यपावनो नीलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभ सुव्रतसिद्ध सप्तवाहनः अमूर्तिरन्त्यो भय हृद्भयनाशनः अनुगुणो महान् अदृत स्वधृतस्वास्य प्राग् वर्धनः धार भृत्कथितो योगी योगीश सर्वका आश्रम क्षामः सुवर्णो वायुवाहनः हा। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः सर्वसहो नियन्ता नियमो यमः सत्त्वं सात्विकः सत्यः सत्य धर्मपरायणः अभिप्रायप्रिया ज्योतिः सुरुचिर्पुत भुग् विभुः सूर्यः सवितार विलोचनः अनन्तो हुत सुखदो नैकजोऽग्रजः अनिर्विन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनात्सनातनतमःलकपिरं व्ययः स्वस्ति दस्वस्ति कृत्स्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः अरोद्रः कुण्डली चक्रि विक्रम यूर्जितसनः शब्दातिगशब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः क्षमिणां वरः विद्रोत्तमो वीतभयः पुण्यश्रवणकीर्तनः पुत्र दुष्कृतिः पुण्यो दुष्वप्रदाशनः ीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशोभ्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुकिरङ्गदः जन जन जन्मादिर्भीमो भीम पराक्रमः पुष्पहासप्रजागरः सत्पथाचार प्राणदप्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्व विदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रवितामहः यज्ञो यज्ञाङ्गो यज्ञवाहनः यज्ञ कृज्ञसाधनः यज्ञान्तकृ दुह्यन्न च आत्मयो निः जातो वैखानः सामगायनः देवकी नन्दन स्रष्टाक्षिति शप्पापनाशनः शङ्ख बृन्दकी चक्रीशाङ्ग रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधो इति वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदम् कीर्तनीयस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानाम् अशेषेण प्रकीर्तितम् य ये इदं श्रुणुयान् नित्यम् यश्चापि परिकीर्तयेत् न प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्त ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धन समुद्ध स्यात् सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजा भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य तत्र कीर्तयेत् यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्य रोगो द्युगिमान् बलरूपगुणं वितः रोगात्तो मुच्यते रोगाद्बद्धो मुचेत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापनः दुर्गान् यतित रत्याशु पुरुष पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपापविशुद्धात्मा यातिर्ब्रह्म सनातनम् न वासुदेव भक्तानामशुभम् विद्यते क्वचित् जन्म मृत्युजराव्याधिभयम् नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुख क्षान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यम् न लोभो न शुभामतिः मतिः भवन्ति भक्तानां पुरुषोत्तमे द्यौस चन्द्राष्ट खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुर गन्धर्वम् सयक्षोरग राक्षसम् जगत्पशे वर्ततेदम् कृष्णस्य सचराचलम् इन्द्रियाणि मनोबुद्धिः सत्त्वम् तेजो बलम् धृतिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः हृदय देवा महाभूतानि धातवः जङ्गमा जङ्गमम् चेदम् जगन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वम् एको विष्णुर्महद्भूतम् पृथग्भूतान्यकषः स्त्रीलोकान् व्याप्यभूतात्मा भुङ्क्ते विश्वभुवव्ययः इमं स्तवम् भगवतो विष्णो व्यासेन कीर्तितम् परेद्य इच्छेत् पुरुष श्रेयत् प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं नान्ति पराभवम् यान्ति पराभवम् इति अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भवजनार्दन श्रीभगवानुवाद यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयोन्नम इति व्यासं वाच वासनाद् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तुतवोन्नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम राम नाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामे रमे रामे मनोरमे सहस्र नाम तत्तुल्यं राम नाम वरानने राम नाम वरान नम इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्र मूर्तये सहस्र सहस्रनामने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः सहस्रकोटि युगधारिणे नमः ओम नमः इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्री विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्री भगवान् उवाच अनन्याश्चिन्तयन्तो मा ये जयापयुभासते तेषां नित्याभियुक्तानां योगक्षेमम् अहाम्यहम् परित्राणाय साधूनाम् विलाशाय च दुष्कृतम् धर्म सम्भवामि युगे युगे आर्ता विषण्णा शिथिराश्च भीता घोरेषु च व्याधिषु वर्तमाना सङ्कीर्त्य नारायण शब्द मात्रम् विमुक्त दुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणाय समर्पयामि